आलसी जनेभ्यो नमो नमः। पश्यन्तु सर्वे, अत्र पौष्टिकं रासायनिकं दुग्धं सिद्धं भवति भवद्भ्यः। अवश्यमेव पश्यन्तु, धेनुं विना हि दुग्धं कथं सिद्धं जातम् एतत् अवगम्यते खलु? अधुना यदि अवगम्यते तर्हि गोपालनं कुर्वन्तु, गोसेवकाः भवन्तु, प्रतिदिनं शुद्धं शुद्धं दुग्धं पिबन्तु। नो चेत् एवं पौष्टिकं रासायनिकं दुग्धं पीत्वा सर्वदा दुःखम् अनुभवन्तु। किं कर्तुं शक्यते अधुना? सर्वे वन्दे गोमातरं वदन्तु। जयतु गोमातरम्।